ॐ श्रीं सौं शरवणभवः शरच्चन्द्रायुधप्रभः शशाङ्कशेखरसुधः शशीमाङ्कल्यरक्षकः सदायुष्यप्रदाता च शतकोटिरविप्रभः शशीवल्लभसुप्रीतः शशीनायकपूजितः शशीनाथचतुर्वक्त्र देवतैत्याभिवन्दितः शशीशार्दिहरश्चैव शम्भुशम्भूपतेशकः शङ्करः शङ्करः प्रीतः शम्यागकुसुमप्रियः शङ्कुकर्णमहाकर्ण प्रमुखाध्यभिवन्दितः शशीनाथः सुधाप्राण नायकः शक्तिपाणिमान् शङ्खपाणिः प्रियः शङ्खो पमषट्कलसुप्रभः शङ्खघोषः प्रियः शङ्ख चक्रशूलाधिगायुधः शङ्करादभिषेकाधि प्रियः शङ्करवल्लभः शब्दब्रह्ममयश्चैव शब्दमूलान्तरात्मकः शब्दप्रियः शब्दरूपः शब्दानन्दः शशीस्तुतः शतकोटिप्रविस्तार योजानायतमन्दिरः शतकोटिरविप्रख्य रत्नसिंहासनात्विदः शतकोटिमहर्षीन्द्र सेवितो भयपाश्वभूः शतकोटिसुरस्त्रीणां नृत्यसङ्गीतकौतुकः शतकोटीन्द्रदिक्पाल हस्तचामरसेवितः शतकोट्यखिलाण्डादि महाब्रह्माण्डनायकः शङ्खपाणिविधिभ्यां च पार्श्वयोरुपसेवितः शङ्खपद्मनिधीनां च कोटिभिः परिसेवितः साशाङ्क्यादित्यकोटिभिः सव्यदक्षिणसेवितः शङ्खपालाद्यष्टनाग कोटिभिः परिसेवितः शशाङ्कारपदङ्गादि ग्रहनक्षत्रसेवितः शशिभास्करभौमादि ग्रहदोषार्दिभञ्जनः शतभद्रद्वयकरः शतभद्राश्चनप्रियः शतपत्रसमासीनः शतभद्रासनस्तुतः शारीरब्रह्ममूलादि शटाधारनिवासकः शतभद्रसमुत्पन्न ब्रह्मगर्भविभेदनः शशाङ्कार्धजटाजूटः शरणागतवत्सलः रकाररूपो रमणो राजीवाक्षो रहोगतः रतीशकोटिसौन्दर्यो रविकोट्युदयप्रभः रागस्वरूपो रागग्नो रक्ताब्जप्रिय एव च राजराजेश्वरीपुत्रो राजेन्द्रविभवप्रदः रत्नप्रभाकिरीटाग्रो रविचन्द्राग्निलोचनः वज्रहस्तसुधावल्ली वामदक्षिणसेवितः वकुलोत्पलकादम्ब पुष्पदामस्वलङ्कृतः वज्रशक्त्यादिसम्पन्न द्विषट्पाणिसरोरुहः वासनागन्धलिप्ताङ्गो वषट्कारो वशीकरः वासनायुक्तताम्बूल पूरिदाननसुन्दरः वल्लभानाथः सुप्रीतो वरपूर्णामृतोदधिः। आज रात तक एक शुभ समाचार मिलने के लिए इस सुब्रह्मण्य स्वामी स्तोत्र को एक बार सुने। इस मंत्र को सिर्फ आप ही सुने क्या इतना काफी है? आपको जो भी लोग जानते हैं सबके साथ इसे शेयर करें, इस वीडियो को लाइक करें। फिर एक वीडियो में मिलते हैं। जय जय शंकर, हर हर शंकर।